सौन्दर्यलहरी। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। तनीयान् सम्पांसुं तव चरणपङ्केरुहभवं विरिञ्चिः सञ्चिन्वन् विरचयति लोकानविकलं। वहत्येनं शौरिः कथमपि सहस्रेण शिरसां हरः संक्षुब्धेनं भजति वसितोद्दूलनविधिम्। अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनया। भयात्रातुं दातुं फलमपि च वाञ्छासमधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ। हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननीं पुरानारी भूत्वा पुररिपुमपि क्षोभमनयत्। स्मरोऽपि त्वां नत्वा रतिनयनलेह्येन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महतां। धनुः पुष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायो धनरथः। तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गात्ते लब्ध्वा जगदिदमनङ्गो विजयते। वनत्काञ्चीदामा करिकलभकुम्भस्तननता परीक्षीणा मध्ये परिणतशरच्चन्द्रवदना। धनुर्बाणान् पाशं शृणिमपि दधाना करतलैः पुरस्तादास्तां नः पुरमतितुराहो पुरुषिका। सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपो पवनवति चिन्तामणिगृहे। शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरीं। महीं मूलाधारे कमिपि मणिपूरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि। मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथं सहस्रारे पद्मे सहरहसि पत्या विहरसे। सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नायमः सः। अवाप्य स्वां भूमिं भुजगनिभमत्युष्टवलयं स्वमात्मानं कृत्वा स्वपिशुकुलकुण्डे कुहरिणी। चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोः नवभिरपि मूलप्रकृतिभिः। चतुश्चत्वारिंशद्वसुदलकलाशत्रिवलया त्रिरेखाभिः सार्धं तव शरणकोणाः परिणताः। त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः। यदा लोकोत्सुक्यादमरललना यान्ति मनसा तपोभिदुष्प्रापाम् अपि गिरिशसायुज्य पदवीम्। नरं वश्यीयांसं नयनविरसं नर्मसुजडं तवापाङ्गालोके पतितमनुधावन्ति शतशः।
गलद्वेणीबन्धाः कुचकलशविस्रश्च सिचयाः हठात्तृट्यत्काञ्च्यो विगलितदुकूला युवतयः क्षितो षट्पञ्चाशद्विसमधिकपञ्चाशदुदके हुतासे द्वाषष्टिः चतुरधिकपञ्चाशदनिले दिवि द्विषट्त्रिंशन्मनसि च चतुष्षष्टिरिति ये मयूखास्तेषामप्युपरि तव पादाम्बुजयुगम् शरज्योत्स्नाशुद्धां शशीतजटाजूटमुकुटां वरत्रासत्राणस्फटिककुटिका पुस्तकगरां सकृन्नत्वा नत्वां कथमिव सतां सन्निधदते मधुक्षीरद्राक्षा मधुरिमधुरेणाः पणितयः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचुदरुणामेव भवतीं विरिञ्चि प्रेयस्यास्तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिः विधदति सतां रञ्जनममी सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वसिन्याद्याभिस्त्वां सह जननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणिश्रीशरणिभिः दिवं सर्वामुर्वीमरुणिमनिमग्नां स्मरति यः भवन्तस्य त्रयस्सद्वनहरिणशालीननयनाः सहोर्वश्यावश्याः कति न गीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधो हरातं ध्यायेद्यो हरमहिषिते मन्मथकलां ससत्यः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्याशु भ्रमयति रवीन्दुस्तनयुगाम् किरन्तीमङ्गेभ्यः किरणनिकुरम्बामृतरसं रुदित्वा माधत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिपैव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया तटिल्लेकातन्वीं तपनशशिवैश्वानरमयीं विषण्णां षण्णामप्युपरि कमलानां तव कलां महापद्माटव्यां हृदितमलमायेन मनसा महान्तः पश्यन्तो ददति परमानन्दलहरीं भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदेव त्वं तस्मै दिशसि निजसायुज्य पदवीं मुकुन्दब्रह्मेन्द्र स्फुटमकुटनीराजितपदाम् त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरात्तं शम्भोः अपरमपि शङ्के हृतमभूत् यदेतत्त्वद्रूपं सकलम् अरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटं जगत्सूते धाता हरिरवति रुद्रः क्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरे सस्थिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवः तवाज्ञामालम्ब्यः क्षणचलितयोर्भ्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता ह्येते शश्वन्मुकुलितकरोत्तंसमकुटाः विरिञ्चिः पञ्चत्वं प्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदो याति निधनम्
वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पः शिल्पं सकलमपि मुद्रा विरचना गतिः प्रादक्षिण्याक्रमणमसनाच्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मात्मनदृशा सपर्यापर्यायास्तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्या प्रतिभयजरामृत्युहरिणीं विपद्यन्ते विश्वे विधिशतमखामुखद्युषदः करालं यक्ष्वेलं कवलितवतः कालकलना न सिंहोस्तन्मूलं तव जननि ताटङ्कमहिमा किरीटं वैरिञ्चं परिहर पुरः कैटभविदः कठोरे कोटीरे स्खलसि जहि जम्भारिमकुटं व्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिर्गृणिभिरणिमात्याभिरभितः निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयन समृद्धिं तृणयतः महासंवत्ताग्निः विरचयति नीराजनविधिं चतुष्षष्ट्या तन्त्रैः सकलमधिसन्धाय भुवनं स्थितः तत्तत्सिद्धिः प्रसवपरतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धादखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदिदं शिवशक्तिः कामः क्षितिरथरविस्सीतकिरणः स्मरोऽहं चक्रस्तदनु च परामारहरयः अमीहुल्लेखाभिस्तिसृभिरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवताम् स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनोः निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिवृतधाराहुतिशतैः शरीरत्वं शम्भोः शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषशेषीत्ययमुभयसाधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं मरुतसि मरुत्सारथिरसि त्वम् आपस्त्वं भूमिः स्त्वयि परिणतायां नहि परं त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवतिभावेन बिभ्रुषे तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविशशिशुचीनामविषये निरालोके लोके निवसति भालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकं शिवं सेवे देवीम् अपि शिवसमानव्यवसितां ययोः कान्त्या यान्त्याः शशिकिरणसारूप्यसरणेः विधूतान्तध्वान्ता विलसति चकोरीव जगति समुन्मीलत्संवित्कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापादष्टादशगुणितविद्यापरिणतिः यथा दत्ते दोषात् गुणमखिलमद्भ्यः पययुवः तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवत्तं जननि महतीं ताञ्जसमयां
यदा लोके लोकान् दहति महति क्रोधकलिते दयात्याया दृष्टिः शिशिरमुपचारं रचयति तटित्वन्तं शक्त्या तिमिरपरिपन्थिस्फुरणया स्फुरन्नानारत्नाभरणपरिणत्येन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरेकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनं तवाधारे मूले सहसमयया लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्याम् उदयविधिमुद्दिश्य दयया सनाथाभ्यां जज्ञे जनकजननीमज्जगदिदम् गतेर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटन्ते हैमं हिमगिरिसुते कीर्तयति यः सनीरे यच्छायाच्छुरनशबलं चन्द्रसकलं धनुषौनासीरं किमति न निबध्नाति धिषणां धुनोतु ध्वान्तं नः तुलितदलितेन्दीवरवनं घनस्निग्धश्लक्ष्णं चिकुरनिकुरुम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये वलमथनवाटी विटपिनां तनोतु क्षेमं नः तव वदनसौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमिरा द्विषां वृन्दैर्बन्दीकृतमिव नवीनार्ककिरणम् अराळे स्वाभाव्यदलिकलभशश्रीभिरलकैः परितन्ते वक्त्रं परिहसति पङ्केरुहरुचिं दरस्मेरे यस्मिन् दशनुरुचि किञ्जल्करुचिरे सुगन्धो माद्यन्ती स्मरदहनचक्षुर्मधुलिहः ललाटं लावण्यद्युतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलं विपर्यासन्यासाथुभयमपि सम्भूय च मितः सुधाले पस्यूतिः परिणमतिराकाहिमकरः भ्रुवो बुक्ने किञ्चित् भुवनभयभङ्गव्यसनिनी त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणं धनुर्मन्ये सव्येतरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति विगूढान्तरमुमे अहस्सूते सव्यं तव नयनमर्कात्मकतया त्रिया मां वामन्ते सृजति रजनीनायकतया तृतीया ते दृष्टिः दरदलितहेमाम्बुजरुचिः समाधत्ते सन्ध्यां दिवसनिशयोरन्तरचरीं विशाला कल्याणि स्फुटरुचिरयोत्याकुवलयैः कृपाधाराधारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगरविस्तारविजया ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजयते कवीनां सन्दर्पस्तबकमकरन्दैकरसिकं कटाक्षव्याक्षेपा भ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूया संसर्गादलिकनयनं किञ्चिदरुणं शिवे शृङ्गाराद्रा तदितरजने कुस्सनपरा सरोषा गङ्गायां गिरिसचरिते विस्मयवती हराहिभ्यो भीता सरसरिह सौभाग्यजननी सखीषु स्मेराते मयि जननि दृष्टिः स करुणा गते कर्णाभ्यन्नं गरुड इव पक्ष्मानि दधति पुराम्भेतुश्चित्तः प्रसमरसविद्रावणफले इमे नेत्रे गोत्राधरपतिकुलोत्तंसकलिके तव कर्णाकृष्टा स्मरसरविलासं कलयतः विभक्तत्रैवर्ण्यं व्यतिकरितलीलाञ्जनतया
विभाति त्वन्नेत्र त्रितयमिदमीशानदयिते पुनः स्रेष्टुं देवान् द्रुहिणहरिरुद्रानुपरतान् रजःसत्त्वं बिभ्रत्तमैति गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामित्रे नेत्रैः अरुणधवलश्यामरुचिभिः न दस्यो नो गङ्गातपनतनयेति ध्रुवमुमं त्रयाणां तीर्थानाम् उपनयसि सम्भेदमनघम् निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहुः सन्तो धरणिधरराजन्यतनये त्वदुन्मेषाज्जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषास्तव दृशः तवापन्ने कन्ने जपनयन पैशून्यचकिताः निलीयन्ते तो ये नियतमनिमेषाः सफरिकाः इयञ्च श्रीर्बद्धज्जदपुटकवाटं कुवलयं जहाति प्रत्यूषे निशिच विघटय्य प्रविशति दृशाध्रागीयस्या दरदलितनीलोत्पलरुचा दवीयान् सन्दीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिर्यता वने वा हन्ये वा समकरनिपातो हिमकरः अराळन्ते पालीयुगलमगराजन्यतनये न केशामाधत्ते कुसुमसरकोदण्डकुतुकं तिरश्चीनो यत्र श्रवणपथमुल्यङ्ग्यविलसन् आपाङ्गव्यासङ्गो दिशति सरसन्धानदिशनाम् स्फुरद्गण्डाभोगप्रतिफलितताटङ्कयुगलं चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारुह्य दृह्यध्यवनिरथमर्केन्दुचरणं महावीरो मारः प्रमथपतये सज्जितवते सरस्वत्याः सूक्तिः अमृतलहरी कौशलहरीः पिबन्त्याः शर्वाणि श्रवणचुलुकाभ्याम् अविरलं चमत्कारश्लाघाचलितशिरसः कुण्डलगणो जनत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते असौ नासा वंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितं वहत्यन्तर्मुक्ताः शिशिरकरनिश्वासगलितं समृद्ध्या यत्तासां बहिरपि च मुक्तामनिधरः प्रकृत्या रक्तायाः तव सुदति दन्तश्च दरुचेः प्रवक्ष्ये स्यादृश्यं जनयतु फलं वेतृमलता न बिम्बं तद्बिम्बः प्रतिफलनरागादरुणिमं तुलामध्यारूढुं कथमिव न लज्जेत कलया स्मितज्योत्स्नाजालं तव वदनचन्द्रस्य पिबतां चकोराणामासीत् अतिरसतया चञ्चुजडिमा अतस्ते शीतांशोरमृतलहरी माम्लरुचयः पिबन्ति स्वच्छन्दं निशि निशि वृषं काञ्चिकधिया अविश्रान्तं पत्युर्गुणगणकथाम्रेडनजपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदग्रासीनायाः स्पर्शिकदुषिदच्छच्च विमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा रणे जित्वा दैत्यानपहृतशिरस्त्रैः कवचिभिः निवृत्तैः चण्डांशा त्रिपुरहरनिर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरशकलाः विलीयन्ते मातः तव वदनताम्बूलकबलाः विपञ्च्या गायन्ति विविधमपदानं पशुपतेः त्वया रप्ते वक्तुं चलितशिरसा साधुवचने त्वदीयैर्माधुर्यैरपलपिततन्त्रीकलरवां
निजां वीणां वाणी निचुलयति चोलेन निभृतम् कराग्रेण स्पृष्टं तुहिनगिरिना वत्सलतया गिरिसेनोदस्तं मुहुरधरपानाकुलतया करग्राह्यं शम्भोः मुखमुकुरवृतं गिरिसुते कथङ्कारं ब्रूमः तव चुबुकमौपम्यरहितं भुजाश्लेषा नित्यं पुरदमैतुः कण्टकवती तव ग्रीवा धत्ते मुखकमलनाळश्रियमियं स्वतस्वेता कालागरुबहुलजम्बालमलिना मृणालीलालित्यं वहति यधदोहारलतिका गले रेकास्तिश्रो गतिगमकगीतैकनिपुणे विवाहव्यानद्धप्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नानाविधमधुररागाकरभुवां त्रयाणां ग्रामाणां स्थितिनियमसेमानैव ते मृणालीमृद्वीनां तव भुजलतानां चतुसृणां चतुर्भिः सौन्दर्यं सरसिजभवस्तौति वदनैः न केऽप्यः सन्तस्यन् प्रथममथनाधन्दकरिपोः चतुर्णां शीर्षाणां सममभयहस्तार्पणधिया नखानामुद्योतैर्नवनलिननागं विहसतां कराणान्ते कान्तिं कथय कथयामः कथमुमे कयाचिद्वा साम्यं भजतु कलया हन्तकमलं यदि क्रीडल्लक्ष्मीः चरणतललाक्षारसचरणं समन्दे स्कन्दद्विपवदनपीतं स्तनयुगं तवेदं नः खेदं हरतु सततं प्रस्नुतमुखं यदालोक्याशङ्काकुलितहृदयो हासजनकः स्वकुम्भो हेरम्बः परिमृशति हस्तेन झटिति अमूते वक्षोजाः अमृतरसमाणिक्यकुतुकौ न सन्देहस्पन्दो नगपतिपताके मनसिनः पिबन्तौ तौ यस्माद् अविदितवधूसङ्गरसिकौ कुमारावत्यापि विरदवदनक्रौञ्चदलनौ वहत्यम्बस्तम्भेरमदनुजकुम्भप्रकृतिभिः समारब्धां मुक्तामणिभिरमलां हारलतिकां कुचभोगो बिम्बाधररुचिभिरन्तःशबलितां प्रतापव्यामिश्रां पुरदमैतुः कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रमिलशिशुराश्वाद्य तव यत् कवीनां प्रौढानामजनिकमनीयः कवयिता हरक्रोधज्वालावलिभिरवलीढेन वपुषा गभीरे तेनाभिसरसीकृतसङ्गो मनसिजः समुत्तस्थौ तस्माद् अचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिरितिः इदेतत्कालिन्दी तनुतरतरङ्गाकृतिशिवे कृशे मध्ये किञ्चित् तव जननि यद्भाति सुधियां विमत्तादन्योन्यं कुचकलशयोरन्तरगतं तनुभूतं व्योमा प्रविशति वनाभिं कुहरिणीं स्थिरो गङ्गावत्तः स्तनमुकुलरोमावलिलता कलावालं कुण्डं कुसुमसरतेजो हुतभुजः रतेर्लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धेर्गिरिसनयनानां विजयते विसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो नमर्मूर्तेर्नारी तिलकसनकैस्तुट्यत इव चिरन्तस्मद्यस्य तुटिततटिनी तीरतरुणा समावस्थास्तेनो भवतु कुशलं शैलतनये कुचो सद्यस्विद्यत्तटघटितकोत्पासभिदुरौ कषन्तौ दोर्मूले कनककलशाभौ कलयता तव त्रातुं भङ्गादलमिति वलग्नं तनुभुवा
विधानत्वं देवी त्रिवलिलवलीवल्लिभिरिव गुरुत्वं विस्तारं क्षितिधरपतिः पार्वती निजात् नितम्बादाचिद्या त्वयि हरणरूपेण निदधे अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतीं नितम्बप्राक्पारः स्थगयति लघुत्वं नयति च करीन्द्राणां शुण्डान् कनककदलीकाण्डपटलीम् उभाभ्याम् ऊरुभ्याम् उभयमपि निश्चित्य भवति सुहृत्ताभ्यां पत्युः प्रणति कठिनाभ्यां गिरिसुते विधिज्ञे जानुभ्यां विबुधकरिकुम्भद्वयमसि पराजेतुं रुद्रं द्विगुणशरघट्पौ गिरिसुते निषङ्गौ जङ्घेते विषमविशुको बाढमकृता यदग्रे दृश्यन्ते दशसरफलाः पादयुगली नकाग्रचत्मानः सुरमकुटशानेकनिशिताः श्रुतीनामोत्थानो ददति तवयो शेखरतया ममाप्येतो मातः शिरसि दयया देहि चरणौ ययोः पाथ्यं पाथः पशुपतिजटाजूटतटिनी ययोर्लाक्षा लक्ष्मीः अरुणहरिचूडामणिरुचिः नमो वाकं ब्रूमो नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते असूयत्यत्यन्तं यदपि हननाय स्पृहयते पशूनाम् ईशानः प्रमदवनकङ्केलितरवे वृषा कृत्वा गोत्रस्खलनमथ वैलक्षणमितं ललाटे भर्तारं चरणकमले ताडयति ते चिरादन्तशैल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वाणैः किलिकिलितमीशानरिपुणा हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायां निद्राणं निशिचर्मभागे च विशदौ वरं लक्ष्मीः पात्रं श्रियमतिसृजन्तौ समयिनां सरोजं त्वत्पादौ जननि जेतश्चित्रमिह किं पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकत्परतुलां कथं वा पाणिभ्याम् उपयमनकाले पुरभिधा यदा दायन्यस्तं दृशति दयमानेन मनसा नखैनाकस्त्रीणां करकमलसङ्कोचशशिभिः तरूणां दिव्यानां हसतैव ते चण्डिचरणौ फलानि स्वस्तेभ्यः किसलयकराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रीमनिसमन्हाय दधतौ ददाने दीनेभ्यः श्रियमनिशमासानुसदृशीम् अमन्दं सौन्दर्य प्रकरमकरन्दं विकिरति तवास्मिन् मन्दारस्तवकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणे षट्चरणताम् पदन्यासः क्रीडा परिचयमिवारब्धु मनसः स्खलन्तस्ते खेलं भवनकलहंसा न जहति अतस्तेषां शिक्षां सुभगमणिमञ्जीररणितः चलादाचक्षाणं चरणकमलं चारुचरिते गतास्ते मञ्चत्वं द्रुहिणहरिरुद्रेश्वरभृतः शिवस्वच्छाया घटितकपटप्रच्छदपटः त्वदीयानां भासां प्रतिफलनरागारुणतया शरीरी शृङ्गारो रसैव दृशां दोग्धिकुतुकम् अराळाकेशेषु प्रकृतिसरला मन्दहसिते शिरीषाभाचित्ते दृशदुपलशोभाकुचतटे रुसं तन्वी मध्ये पृथुरुरसिजारोहविषये जगत्त्रातुं शम्भोः जेति करुणा काचिदरुणा समानीतस्तद्भ्यां मणिमुकुरतामम्भरमणिः भयादन्तर्बद्धस्तिमितकिरणश्रेणिमसृणः ददाति त्वद्वक्त्रं प्रतिफलितमस्रास्तविकचं
निरातङ्कं चन्द्रा निजहृदयं पङ्केरुहमिव कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलाभिः कर्पूरैर्मरकतकरण्डं निबिडितम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूयो निबिडयति नूनं तव कृते पुरारातेरन्तः पुरमसि ततस्वच्छरणयोः सपर्या मर्यादा तरलकरणानामसुलभा तथा ह्येते नीताः शतमकमुखासिद्धिमतुलां तव द्वारोपान्तः स्थितिभिरणिमात्याभिरमराः कलत्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः महादेवं हित्वा तव सति सती नाम चरमे रुचाभ्यामासङ्गः कुरवकतरोरप्यसुलभः गिरामाहुर्देवीं गृहिणीम् आगमविदो हरेः पत्नीं पद्मां हरसहचरीमत्रितनयां तुरीया कापि त्वं दुरिदिगमनिस्सीममहिमा महामाया विश्वं भ्रमयसि परब्रह्ममहिषी समुद्भूतस्थूलस्थनभरमुरश्चारुहसितं कटाक्षे कन्दर्पाः कुसुमितकदम्बद्युतिवपुः हरस्य त्वद्भ्रान्तिं मनसि जनयामास मदनो भवत्या ये भक्ताः परिणतिरमीषामि यमुमे कदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिन्ने जनजलं प्रकृत्या मूकानाम् अपि च कविता कारणतया कथा दत्ते वाणी मुखकमलताम्बूलरसतां सरस्वत्या लक्ष्म्यां विधिहरिसपत्नो विहरते रतेः पातिव्रत्यं शिथिलयति रम्येन वपुषा चिरञ्जीवन्नेव क्षपितपशुपाशव्यतिकरः परानन्दाभिख्यं रसयति रसं त्वद्भजनवान् निधे नित्यस्मेरे निरवधि गुणे नीतिनिपुणे निराघातज्ञाने नियमपरचित्तैकनिलये नियत्या निर्मुक्ते निखिलनिगमान्तस्तुतिपदे निरातङ्के नित्ये निगमय ममापि स्तुतिमिमाम् प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासूते चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणं त्वदीयाभिर्वाक्भिः स्तव जननि वाचां स्तुतिरियं त्वदीयाभिर्वाक्भिः तव जननि वाचां स्तुतिरियम् इति श्री शंकर भगवत्पादाचार्य विरचित सौंदर्य लहरी संपूर्णम्।